నమో పద్మావత్యై నమః. తిరుచానూరు దివ్యక్షేత్రంలో మనం అమ్మవారి కళ్యాణాన్ని వీక్షించే భాగ్యాన్ని పొందుతున్నాం. తిరుచానూరు పరమ పవిత్రమైనటువంటి దివ్యక్షేత్రం. ఈ క్షేత్రం నుండి అమ్మవారి కళ్యాణం శ్రీ వెంకటేశ్వర భక్తి ఛానల్ సభక్తిపూర్వక ప్రత్యక్ష ప్రసారంలో ఈరోజు వీక్షించే భాగ్యాన్ని పొందుతూ ఉన్నాం. ప్రారంభంలో మనం ఈశానాం జగతోస్య వెంకటపతేర్ విష్ణోపరాం ప్రేయసీం అని విన్నాం. అది దేవభాష అయిన సంస్కృత భాషలో ఉంటుంది. ఒక్క మాటలో దాన్ని తెలుగులోకి మనం చెప్పుకున్నప్పుడు, ఒక తామర పుష్పములో నిలిచి 2 తామర పుష్పములను 2 చేతులతో ధరించి శ్రీ వెంకటేశ్వరుని వక్షస్థలములో నిత్య నివాసం చేయుచు ఆ స్వామి యొక్క ప్రేమకు పాత్రురాలై మనందరి పట్ల వాత్సల్యమును కలిగి మనకు తల్లి అయి మనకు తండ్రి అయినటువంటి భగవానుడు మన దోషములను చూచి మన పైన కోపగించకుండా అతనిలో ఉన్నటువంటి క్షమాగుణాన్ని పెంపొందింపచేయచ్చు మనలను స్వామి కటాక్షానికి పాత్రలను చేసేటటువంటి పరమ పూజ్యనీయురాలైనటువంటి తల్లి అయినటువంటి పద్మావతి అమ్మవారికి కరములు మోర్చి నమస్కరిస్తూ ఉన్నాను అని ఆ శ్లోకానికి చక్కగా మనం తెలుగులో అన్వయం చేసుకోవచ్చు. అమ్మవారి కళ్యాణం వీక్షించడం ఆనందదాయకం. అభయప్రదాయిని అపారమైనటువంటి కృపా కటాక్ష వీక్షణ కిరణములను మనపైన ప్రసరింపజేస్తుంది. అమ్మవారు ప్రసరింపజేసేది కృపా కటాక్ష వీక్షణ కిరణములను మనపైన ఎప్పుడు కూడా ప్రసరింపజేస్తుంటుంది చల్లని చూపులతో. ఎందుకంటే చంద్ర సహోదరి అని మనం విన్నాం కాబట్టి చంద్రుడు చల్లదనాన్ని ఇస్తాడు. అమ్మవారి చూపులు చల్లని చూపులతో మన కటాక్షిస్తుంది. అర్చక స్వామి వారు పాంచరాత్రాగమాన్ని అనుసరించి నిర్వహించేటటువంటి కైంకర్యాన్ని వీక్షిద్దాం, మంత్రాలను విందాం. प्रजापतिरासीत् यरोमध्वासीत् ततः प्रजा असृजत तस्मान्मधुषि प्रचलनमिवास्ति तस्मान्मधुषा न प्रचरन्ति यातयामहि आज्येन प्रचरन्ति यज्ञो वा आज्यम् यज्ञेनैव यज्ञं प्रचरन्ति राजामत्वाय पत्न्यवेक्षते मिथुनत्वाय प्रजाच्यै यत्पै पत्नी यज्ञस्य करोति मिथुनन्दत् अथो पत्न्या एवैष यज्ञस्यान्वारम्भो न वच्छित्ति अदेभ्यं वा एतत् करोति यत्पत्न्यवेक्षते गार्हपत्येधिष्ठैर्मेध्यत्वाय आहवनीयमभ्युद्रवति यज्ञस्य सन्तत्यै तेजो तेजो नुक्रेहीत्याह तेजो वा अग्निः तेज आज्यम् तेजदैव तेजः समर्थयति अग्निस्ते तेजो मावनेदित्याहिगुंसानि स्भ्यस्य वर्त्मनं सारयति यज्ञस्य सन्तत्यै अग्नेर्जुह्वासिसोर्देवानामित्याह यथा यजुरेवैतत् धाम्ने धाम्ने देवेभ्यो यजुषे ऋषे भवेद्याह आशिषमेवैतामाशास्ते तत्वा अतः पवित्राभ्यामेवोत्पुनाति यजमानो वा आज्यम् प्राणापानो पवित्रे यजमान एव प्राणापानो दधाति पुनराहारम् एवमेव प्राणापानो सञ्चरतः शुक्रमसि ज्योतिरसि तेजोऽसीत्याह रूपमेवास्यैतं महिमानं जाजष्टे त्रिर्यजुषा प्रजैमे लोकाः येषां लोकानामाप्यै त्रिः प्रजावृद्धियज्ञः अथो मे क्षत्पाय अथाज्यवतीभ्यामपः रूपमेवासामेतत्पर्णं दधाति अभिवाहुताहुः यथा हवैयोषा सुपर्णको हिरण्यं पेशकं गृह्णति रूपाण्यास्ते एवमेता एतर्हि आपो वै सर्वा देवताः येषा विश्वेषां देवानां तनूः यदाज्यं तद्रोहयोर्मीमापुंसा जामि स्यात् यद्यजुषाव उत्पुनीयात् छन्दसाव उत्पुनाद्यजामित्वाय अथो पितुनत्वाय सावित्र्यच्च सवितुर्प्रसूतं मे कर्म सतुति सवितुर्प्रसूतमेवास्य कर्म भवति
वक्षोगाविद्रिया दृष्टवृद्धत्वाय अद्भिरेव औषधीः सन्मयति ओषधीभिः पशून् पशुभिर्यजमानम् शुक्रं वा शुक्रायाञ्ज्योतिष्पाज्योतिष्यर्चिष्पार्चिषीत्याह सर्वत्वाय पर्याप्त्या अनन्तरायाय देवासुराः संयत्ता आसन् स एतमिन्द्राज्यस्यावकाशमपश्यत् तेनावैक्षता ततो देवाभवन् परासुराः य एवं विद्वानाज्यमपेक्षते भवत्यात्मना परास्य भ्रातृव्यो भवति ब्रह्मवादिनो वदन्ति यदाज्येनान्यानि हवीगुष्यभिकारजति अथ केनाज्यमिति सत्येनैव ब्रूयात् चक्षुर्वै सत्यं सत्येनैवैनदभिकारजति ईश्वरो वा एषोऽन्धो भवितोः यश्चक्षुषाज्यमवेक्षते निवीर्यादे एक्षेत प्राधारात्मन् चक्षुः अभ्याज्यं धारयति आज्यं गृह्णाति छन्दागुं शिवा आज्यं छन्दागस्यैव प्रीणाति चतुर्जुष्पां गृह्णाति चतुष्पारः पशवः पशूनेवावरुन्धे अष्टावपभृति अष्टाक्षरा गायत्री गायत्रः प्राणः प्राणमेव पशुषु दधाति चतुर्ध्रुवायां चतुष्पादः पशवः पशुष्पेयोपरिष्टात् प्रतिष्ठति यजमानदेवत्या वैजुः भ्रातृव्यदेवत्योपभृत् चतुर्जुष्पां गृह्णन् भूयो गृह्णीयात् अष्टावपभृति गृह्णन् कनीयः यजमानादेव भ्रातृव्यमुपस्थितिं करोति गौर्वै सृजः चतुर्जुष्पां गृह्णाति तस्मात् चतुष्पदी अष्टावपभृति तस्मादष्टादशः चतुर्ध्रुवायां तस्मात् चतुस्तमा गामेव तत्सर्गुस्करोति सास्मै सर्गुस्कृते नमूर्चं दुहे यज्जुष्पां गृह्णाति प्रजायेभ्यस्तत् यदुपभृति प्रजायानुयाजेभ्यस्तत् सर्वस्मै वा यज्ञाय गृह्यते यद्ध्रुवायामाज्यम् आतो देवीरग्रे वोऽग्रे वैद्याः रूपमेवासामेतं महिमानं यादष्टे अग्रे वै यज्ञन्न यदाग्रे यज्ञपतिमित्याः अग्रे एव यज्ञन्नजन्ति अग्रे यज्ञपतिं युष्मान्द्रो वृणीरवृत्रतोर्ये योजमिन्द्रमवृणीत्थं वृत्रतोर्य इत्याह वृत्रगुंहः निश्यन्निन्द्रापो वग्रे आपोहेन्द्रं वग्रे संज्ञामेवासामेतस्सामानं याचष्टे प्रोक्षितास्थेत्याः तेनापः प्रोक्षिताः अग्निर्देवेभ्यो निराजताम् कृष्णो रूपं कृत्वा स वनस्पतीन् प्राविशत् कृष्णोऽस्याकरेष्ठोऽग्निजेत्वा स्वाहेत्याह अग्निजेवैनञ्जुष्टं करोति अथो अग्नेरेवमेधमवरुन्धे वेदसि बर्हिषेत्वा स्वाहेत्याह प्रजा वै बर्हिः पृथिवी वेदिः प्रजा एव पृथिव्यां प्रतिष्ठापयति बर्हिरसि सृभ्यस्त्वा स्वाहेत्याह प्रजा वै बर्हिः यजमानसृजः यजमानमेव प्रजासु प्रतिष्ठापयति दिवे त्वान्तरिक्षायत्वा पृथिव्यै बर्हिरासाद्य प्रोक्षति एभ्य एवैनं लोकेभ्यः प्रोक्षति अथ ततः सह सृजा पुरस्तात् प्रत्यञ्चं ग्रन्थिं प्रत्यक्षति प्रजा वै बर्हिः यथा सूच्यै कालाः पुरस्ताद्यन्ति तादृगेव तत् स्वधा पितृभ्यैत्याह स्वधा कालो हि पितॄणाम् ऊर्ध्वपरिहिषद्भ्यैः दक्षिणाधीश्रोणेरोत्तरस्यैरनैरसम्पत्यै मासा वै पितरो बर्हिषदः मासामेव प्रीणाति मासा वा ओषधीर्वर्धयन्ति मासाः पचन्ति समृद्ध्यै अनविस्कन्दतः पर्जन्यो वर्षै यत्रैतदेवं भुजते ऊर्जा पृथिवीं गच्छतेत्याह पृथिव्यामेवोर्जं ददाति तस्मात् पृथिव्या ऊर्जा भुजते ग्रन्थिं विस्रगुंसयति प्रजनयत्येव तत् ऊर्ध्वं प्राञ्चमुद्गूढं प्रत्यञ्चमागच्छति तस्मात् प्राचीनकं रेतो हीयते प्रतीची प्रजा जायन्ते विष्णोस्तु भोसीत्याह यज्ञो वै विष्णुः यज्ञस्य दुर्जैः पुरस्तात् प्रस्तरं गृह्णाति मुख्यमेवेनं करोति इयन्तं गृह्णाति प्रजापतिना यज्ञमुखेन संविदम् इयन्तं गृह्णाति यज्ञपरुषा संविदम् इयन्तं गृह्णाति एतावत् पुरुषे वीर्यम्
वीर्यसंविदम् अपरिमिदं गृह्णाति अपरिमिदस्यापरुच्यै तस्मिन् पवित्रे अपि यजमानो वै प्रस्तरः प्राणापानो पवित्रे यजमान एव प्राणापानो दधाति पूर्णामृतसंवास्पृणामीयजुरेवेदम् स्वास्थं देवेभ्य जिज्ञाः देवेभ्य एवेन स्वास्थं करोति बहिः स्पृणाति प्रजावि बहिः पृथिवी वेदिः प्रजा एव पृथिव्यां प्रतिष्ठापयति अनतिदृष्ट्यग्स्पृणाति प्रतिदेवैनं पशुभैरनतिदृष्ट्यं करोति भारजं प्रस्तरं परिधीन् परिदधाति यजमानो वै प्रस्तरः यजमान एव स्वयं परिधीन् परिदधाति गन्धर्वोऽपि विश्वावसुरुच्याः विश्वमेवायुर्यजमाने दधाति इन्द्रस्य बाहुरसि दक्षिणैत्याः इन्द्रिजमेव यजमाने दधाति मित्रावरुणोत्तोत्तरतः परिधत्तामित्याः प्राणापानो मित्रावरुणौ प्राणापानामेवास्मिन् दधाति सूर्यस्त्वापुरस्तात्पाद्वित्याः रक्षसामपहत्यै कस्याश्चिरभिजस्यायित्याः अपरिमिता देवैनं पाति वीतिहोत्रन्त्वाकभजित्याः अग्निमेव होत्रेण समर्थयति युमन्तको समिधेमहीत्याः समिध्यै अग्ने बृहन्तमद्धरयित्याः वृद्ध्यै दिशो यन्त्रे स्थयित्याः दिशायत्यै विदीशीनाग्रेण दधाति प्रतिष्ठित्यै वसूनागो रुद्राणामादित्या नागो सरसिधीरेत्याः देवतानामेव सदने प्रस्तरगुं सारयति जुहोरसि घृताशीनाम्नेत्याः असौ वै जुहुः अन्तरिक्षमपभृत् पृथिवी ध्रुवा तासामेतदेव प्रियन्नाम यद्घृताचीति यद्घृताचीत्याः प्रियेणैवैनाम्ना सारयति एता असतं सुकृतस्य लोकैत्याः सत्यं वै सुकृतस्य लोकः सत्य एवैनाः सुकृतस्य लोके तारयति आविष्णो बाहीत्याः यज्ञो वै विष्णुः यज्ञस्य धृत्यैः पाहि यज्ञं पाहि यज्ञपरिं पाहि मा यज्ञनिजमित्याः यज्ञायजमानायात्मने तेभ्य एवाशमाशास्त्रेणार्ते अग्निना वै होत्रा देवासुरानभ्यभवन् अग्निजे समिध्यमानाजानुब्रूहीत्याः भ्रातृव्यामि भूत्यै एकविंशतिविद्मदारूणि भवन्ति एकविंशो वै पुरुषः पुरुषस्याब्दै पञ्चदशेत्मदारूण्यभ्या दधाति पञ्चदश वा अर्धमासस्य रात्रजः अर्धमासशः संवत्सरः आप्यते त्रीन् परिधीन् परिदधाति ऊर्ध्वे समिधा वा दधाति अनुजातेभ्यः सपितमतिशिनश्री षट्सम्पद्यन्ते षड्वा ऋतवः ऋतूनेव प्रीणाति वेदेनोपवाचेति प्राजापत्यो वै वेदः प्राजापत्यः प्राणः यजमान आहवनीयः यजमान एव प्राणं दधाति त्रयोपवाचयति त्रयो वै प्राणाः प्राणानेवास्मिन् दधाति वेदेनोपयच्य श्रुवेण प्राजापत्यमाघारमाघारयति यज्ञो वै प्रजापतिः यज्ञमेव प्रजापतिमुखत आरभते अथो प्रजापतिः सर्वा देवताः सर्वा एव देवताः प्रीणाति अग्निमग्निस्त्रिः समृद्धित्याः प्रजा वै यज्ञः अथो रक्षसामपहत्यै परिधीन् सम्माष्टि पुनान्त्येवैनानु त्रिस्त्रिः सम्माष्टि प्रियावृद्धिर्यज्ञः अथो मेध्यत्वाजा अथो एते वै देवाश्वाः देवाश्वानेव तत्सम्माष्टि स्वर्गस्य लोकस्य समष्ट्यै आसीनोऽन्यमाघारमाघारयति तिष्ठन्मन्यम् यथा नो भारतं वा युञ्ज्यात् एवमेव तदध्वर्युर्यज्ञञ्जुरक्ति स्वर्गस्य लोकस्याभ्यूढ्यै वहन्त्येनं ग्राम्याः पशवः य एवं वेद भुवनमधिप्रथस्वेत्याह यज्ञो वै भुवनम् यदि एव यजमानं प्रजया पशुभिः प्रथयति अग्नेयष्टरिदं नमजित्याह अग्निर्वै देवानां यष्टाः य एव देवानां यष्टाः तस्मा एव नमस्करोति जुह्वे जग्निस्त्वाः वैर्देव यज्ञाया उपभृतेः देवस्त्वास्विदाः वैर्देव यज्ञाया इत्याह आग्नेयेवे जुहुः सावित्र्युपभृत् ताभ्यामेवैने प्रसूतादत्ते अग्ना विष्णु मा वामक्रमिषविद्याः अग्निः पुरस्ताद् विष्णुर्यज्ञः पश्चात् ताभ्यामेव प्रतिप्रोष्याद्याक्रामति विजहाधां मामासन्ताः तमित्याह हिंसायै लोकं मे लोककृतौ कृणुतमित्याह
आशिषमेवैतामाशा आस्ते विष्णोस्थानमसीत्याह यज्ञो वै विष्णुः एतत् खलु वै देवानामपराजितमायतनम् यद्यज्ञः देवानामेवापराजित आयतने तिष्ठति इत इन्द्रो अकृणोत् वीर्याणीत्याह इन्द्रियमेव यजमाने दधाति समारभ्योऽर्थो अध्वरोति विस्पृशमित्याह वृद्ध्यैः आघारमाघार्यमाणमनुसमारभ्य एतस्मिन् काले देवाः सुवर्गम् लोकमाजन् साक्षादेव यजमानः सुवर्गम् लोकमेति अथो समृद्धेनैव यज्ञेन यजमानः सुवर्गम् लोकमेति अहृतो यज्ञो यज्ञपतेत्याहानार्ते इन्द्रावान् स्वाहेत्याह इन्द्रियमेव यजमाने दधाति बृहद्भा इत्याह स्वर्गो वै लोको बृहद्भाः स्वर्गस्य लोकस्य समष्ट्यै यजमानदेवत्या वै जुहुः भ्रातृविजदेवत्यो बभृदु प्राणाघारः यत्सर्गस्पर्शयेत् भ्रातृविजयस्य प्राणम् दध्यात् असर्गस्पर्शयन्नत्याक्रामति यजमान एव प्राणम् दधाति त्रिष्चरितामासुचरिते भजेत्याह अग्निर्वाव पवित्रम् वृजनमृतम् दुश्चरितम् ऋजुकर्मगं सत्यगं सुचरितम् अग्निरेवैनम् वृजनादमृता दुश्चरितात् पाति ऋजुकर्मे सत्ये सुचरिते भजति तस्मादेवमाशा आस्ते आत्मनो गोपीठाय शिरो वा एतद्यज्ञस्य यदाघारः आत्मा ध्रुवा आघारमाघार्य ध्रुवागो समनक्ति आत्मन्नेव यज्ञस्य शिरः प्रतिदधाति विस्सपनक्ति बौहि प्राणापानौ तदाहुः त्रिरेव समञ्ज्यात् त्रिधा शिर इति शिर इवैतद्यज्ञस्य अथो त्रयो वै प्राणाः प्राणानेवास्मिन् दधाति मखस्य शिरोसि सञ्ज्योतिषा ज्योतिरङ्गामित्याह ज्योतिरेवास्मा उपरिष्टात् दधाति सुवर्गस्य लोकस्यानुख्यात्यै धिष्णिया वा एतेन्युप्यन्ते यद्ब्रह्मा यद्धोता यदध्वर्युः यदग्नीत् यद्यजमानः तानुजरन्तरेजात् यजमानस्य प्राणान् सङ्कर्षेत् प्रमायुकस्यात् प्रोढाशमपगृह्य सञ्चरत्यध्वर्युः यजमानायैव तल्लोकगंशति दास्य प्राणान् सङ्कर्षति न प्रमायुको भवति पुरस्तात् प्रत्यङ्गासीनः इडाजा इडामा दधाति अस्यागुंहोत्रे पशवो वा इडाः पशवः पुरुषः पशुष्वेव पशून् प्रतिष्ठापयति इडाजैव येषाम् प्रजातिः ताम् प्रजातिम् यजमानोऽनुप्रजायते द्विरङ्गुलापनक्ति पर्वणोः द्विराद्यजमानः प्रतिष्ठित्यै सकृदुपस्तृणाति द्विरा दधाति सकृदभिकारयति चतुः सम्पद्यते चत्वारि वै पशोः प्रतिष्ठानानि यावानेव पशुः तमुपह्वजते मुखमिव प्रत्युपह्वजेत सम्मुखानेव पशूनुपह्वजते पशवो वा इडाः तस्मात् सान्वारभ्य अध्वर्युणा च यजमानेन च उपहूतः पशुमानसानीत्याह उपह्येनोपजते होता इडायै देवतानामुपहरे उपहूतः पशुमान् भवति एवं वेद याम् वैहस्याविडामा दधाति वाचः सा भागधेयम् यामुपह्वजते प्राणानापुंसा वाचम् चैव प्राणागुश्चावरुन्धे अथवा एतर्ह्युपहूतायामिडायाम् पुरोडाशस्यैव परिहिषतो मीमापुंसा यजमानम् देवा अब्रुवन् हविर्नो निर्वपेति नाहमभागो निर्वप्स्यामीत्यब्रवीत् अमया भागजानुवक्ष्यते दिवागब्रवीत् नाहमभागा पुरोणुवाक्या भविष्यामीति पुरोणुवाक्या नाहमभागा याच्या भविष्यामीति याच्या न मया भागेन वषट्करिष्यते वषट्कारः यद्यजमानभागम् निधाय पुरोडाशम् बर्हिषतम् करोति तानेव तद्भागिनः करोति चतुर्धा करोति चतस्रो दिशः ऋक्ष्वेव प्रतिष्ठति बर्हिषतम् करोति यजमानो वै पुरोडाशः प्रजा बर्हिः यजमानमेव प्रजासु प्रतिष्ठापयति तस्मादस्थान्याः प्रजा प्रतिष्ठन्ति मागुंसेनान्याः अथो खलु बाहुः दक्षिणा वा एताः परिजज्ञस्यान्तर्वेद्यवरुध्यन्ते यत्पुरोडाशम् बर्हिषतम् करोतीति चतुर्धा करोति चत्वारो रोच्येतेह परिजज्ञस्य द्विजः
ब्रह्माहोताद्धर्युरग्नीर् तमभिरुषेत् इदं ब्रह्मणः इदगुं होतुः इदमद्धर्योः इदमग्नीरैरि यदैवारः सौम्येद्धरेत् आदेशवृत्तिभ्यो दक्षिणानि लीयन्ते तादृगेव तत् अग्निधे प्रथमाजा दधाति अग्निमुखाग्युर्धिः अग्निमुखामेव धिञ्जमानार्ध्नोति सकृतुपस्तीर्जद्विरादधत् उपस्तीर्जद्विरभिघारयति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतूनेव प्रीणाति देतेन ब्रह्मणे ब्रह्मभागं परिहरति प्राजापत्यो वै वेदः प्राजापत्यो ब्रह्मा सविता यज्ञस्य प्रसूच्यै अथ काममन्येन ततोहोत्रे मध्यं वा एतद्यज्ञस्य यद्धोता मध्यत एव यज्ञं प्रीणाति अथाध्वर्यवे प्रतिष्ठा वा एषा यज्ञस्य परध्वर्युः तस्माद्धवर्यज्ञस्यैतामेवावृतमनु अन्यारक्षिणानि लीयन्ते यज्ञस्य प्रतिष्ठित्यै अग्निपत्नीत् सकृत् सकृत् समृद्धीत्याह पराङ्गि बह्ये तर्हि यज्ञः इशिदादेव्याहोतार इत्याह इशिदगुं हि कर्म क्रियते भद्रवाक्याय प्रेषितो मानुषः सूक्तवाकाय सूक्ता ब्रूहीत्याह आशशमेवैतामाशास्ते स्वकादैर्याहोतृभ्य इत्याह यज्ञमेव तत्स्वका करोति स्वस्तिर्मानुषेभ्य इत्याह आशिषमेवैतामाशास्ते शय्योर्ब्रूहीत्याह शय्युमेव पारहस्पत्यं भागहेजेन समर्थयति अथ सृजावनष्टभ्यां वाजवतीभ्यां व्यूहति प्रतिष्ठा वा अनुष्टुग् अन्नं वाज प्रतिष्ठित्यै अन्नाद्यस्यावरुध्यै वाजेञ्जुहोमुहति गातानेव भ्रातृव्यान् प्रलुदते प्रतीतिमुपभृतम् यदिष्यमाणानेव प्रलुदते सविषुच एवापोज्य सपत्नादु यजमानः अस्मिन् लोके प्रतिष्ठति ताभ्यां विप्रतिष्ठो हि वसुभ्यस्त्वारुद्रेभ्यस्त्वारिद्रेभ्यस्त्वेत्याह यथा यजुदेवैतत् सृक्षुप्रस्तरमनग्नि इमे वै लोकास्सृच यजमानः प्रस्तरः यजमानमेव तेरसानग्नि त्रेधानग्नि त्रय इमे लोकाः తిరుచానూరు పద్మావతి అమ్మవారి కళ్యాణోత్సవంలో హోమకైంకర్యాన్ని వీక్షిస్తూ వేదాన్ని వింటూ అమ్మ అనుగ్రహానికి పాత్రనవుతున్న సందర్భంలో మాంగళ్య పూజకు సన్నద్ధమయ్యారు పాంచరాత్ర ఆగమాన్ని అనుసరించి అర్చకవర్యులు. క్షీరసాగరంలో ఆవిర్భవించినటువంటి తల్లి క్షీరము చేత మాంగళ్యములకు పూజ చేయటం చాలా విశేషం. అందుకనే అమ్మవారిని గురించి అధర్వణ వేదంలో చెప్తారు. వేదములు అనేక ఉన్నాయి. అందులో ఋగ్యజు సామ అధర్వణ వేదంలో, అధర్వణ వేదంలో ఒక చోట అంటారు, సమస్త ప్రాణులు హృదయమునందు ఉంటూ మంగళస్వరూపిణి యౌ శుభములను చేకూరుస్తూ తేజోరూపమైనటువంటి గుణముతో విరాజిల్లుతూ అనేక విధములైన ఆభరణముల చేత ప్రకాశిస్తూ బంగారు వన్నెగల వస్త్రమును ధరించి స్వర్ణ పద్మములను ధరించి విష్ణువు యొక్క ఎడమ భాగమున వేంచేసి ఉన్నటువంటి సకల ప్రాణికోటిని కాపాడే తల్లి, నీకు మా నమస్కారము. అంతేకాకుండా ఉల్లాసపల్ల వితపానిచ సప్తలోకే నిర్వాహకోరకతనేమకటాక్షలీలాన్ శ్రీరంగహర్మితల్ దీపరేఖాం శ్రీరంగరాజమహిషీం శ్రీయమాశ్రయామః అని చెప్తూ మరి మాంగళ్యములు పరమ పవిత్రమైనటువంటివి. అమ్మవారికి అలంకరింపజేయబోయే మాంగళ్యములను దర్శించడం కూడా ఎంతో పుణ్యప్రదమైనటువంటిది. శ్రీ వెంకటేశాంతరంగంబునన్ వసించుతున్, శ్రీ వెంకటేశాంతరంగంబునన్ వసించుతున్, నీవు లోకాంతరంగవై సర్వలోకంబులందు నీ దృష్టిలను పరపుతున్ చల్లగా పర్యవేక్షించి రక్షించుతున్, సర్వాంతర్యామి వై సర్వజీవులకు తల్లివై పోషించు భారమున్ వహించి దయాసాంద్రవై ఎల్లరన్ సమానాంతరంగమ్మనన్ ప్రేమించి కాపాడుతున్నట్టు బో తల్లి సర్వవేద వేదాంగ పారంగత. అమ్మా పద్మావతి, నీకు మా నమస్కారం. ఎందుకంటే అందరినీ కూడా చల్లని చూపులతో అనుగ్రహించేటటువంటి తల్లివి నీవు. పద్మోద్భవ సుందరి పద్మదళాయతాక్షి శ్రీ పద్మనాభుని దేవేరి పద్మావతి, మా మానస పద్మ నివాసినివై మము దయగను తల్లి కరుణ రసాంతరంగా శ్రీ అలర్మేల్మంగ. వేదంబులు 4 తీరంబులై అమర. ఇప్పటిదాకా వేదాన్ని విన్నాం. వేదార్థసార పుల్లాబ్జ సరసయందు వేద ధర్మాది దేవవై నిండు కొలువుండు తల్లి కరుణ రసాంతరంగ శ్రీ అలర్మేల్మంగ. ఇలా అమ్మవారిని
కరుణ రసాంతరంగా అని సంబోధిస్తున్నాం. వెంకటేశాంతరంగా, కరుణ రసాంతరంగా, శ్రీ వెంకటేశాంతరంగా, కరుణ రసాంతరంగా, అలర్మేల్ మంగ, శ్రీ వెంకటేశాంతరంగా, కరుణ రసాంతరంగా, అలర్మేల్ మంగ అని అమ్మవారిని ఎలా ప్రార్థిస్తే అలా అమ్మవారి అనుగ్రహం పరిపూర్ణంగా లభిస్తుంది. మరొకసారి ప్రస్తావన చేసుకుందాం. శ్రీ వెంకటేశాంతరంగా, కరుణ రసాంతరంగా, అలర్మేల్ మంగ. నమో నమః. అథో అతిరిక్తేనైవాతిరిక్తమాప్రావరుంధే వేదిర్దేవేభ్యో విలాయత తాం వేదేనాంపవిందన్ వేదేన వేదిం వివిదుః పృథివీం సామప్రదే పృథివీ పార్థితాని గర్భం పిబద్ధి భువనేష్మంతః తదో యజ్ఞో జాయతే విశ్వదానితి పురస్తాత్ స్తంభయజుషో వేదేన వేదభూతం మాష్టిర్విద్యై అథో యద్వేదశ్చ వేదిశ్చ భవతః మిథునపాయ ప్రజాచి ప్రజాపతేర్వా ఏతాని శ్మశ్రూణి యద్వేదః పత్రయా ఉపస్థాస్యతి మిథునమేవ కరోతి విందతే ప్రజాం వేదగుంహోరామదీయాత్ స్తృణన్నేతి యజ్ఞమేవ తత్సంతనోద్యోతరస్మాదర్థమాసాద్ అగుంసంతరముత్తరేర్థమాస ఆలభతే తల్కాలే కాల ఆగతే యజతే బ్రహ్మవాదినో వదంతి సత్వాధ్వర్యు స్యాద్ యో యరో యజ్ఞం ప్రయుంక్తే తదేనం ప్రతిష్టాపయతీతి పాతాత్మాధ్వర్యుర్యజ్ఞం ప్రయుంక్తే దేవాగాతుమిదో గాతుం విత్పాగాతుమితేత్యాహ యత ఏవ యజ్ఞం ప్రయుంక్తే తదేనం ప్రతిష్టాపయతి ప్రతిష్ఠతి ప్రజయా పశుభిర్యజమానః.
करोमीत्याह आत्मनश्चेजमानस्य जानात्यै सन्त्वाज समायुषा सम्प्रजयेत्याह आशशमेवैतामाशास्ते पूर्णपात्रे अन्ततो दुष्टुभा चतुष्पद्वा एतच्छन्दः प्रतिष्ठितं पत्रुजै पूर्णपात्रे भवति अस्मिन् लोके प्रतिष्ठानीति अस्मिन्नेव लोके प्रतिष्ठति अथो वाग्वा अनुष्टुक् वाङ्मिथुनम् आभोरेतः प्रजननम् एतस्माद्वै मिथुनाद् विद्योतमानस्तनयनुवर्षति रेतः सिञ्चन् प्रजाः प्रजनयन् यद्वै यज्ञस्य ब्रह्मणा युज्यते ब्रह्मणा वै तस्य विमोकः अद्भिः शान्तिः विमुक्तं वा एतर्हि जोक्त्रं ब्रह्मणा आदायेनत्पत्नी सहापगृह्णीते शान्त्यै अञ्जलौ पूर्णपात्रमानयति वेद एवास्यां प्रजां दधाति प्रजया हि मनुष्यः पूर्णः मुखं विवृष्टे अपपृथस्यैकरूपं कृत्वोत्तिष्ठति परिवेशो वा एष वनस्पतीनां यदुपवेशः य एवं वेद विन्दते परिवेष्टारं तमुत्करे यन्देवा मनुष्येषु उपवेशमधारयन् ये अस्मदपचेतसः तानस्मभ्यमिहाकरु उपवेशोपविद्धिनः प्रजां पुष्टिमथोधनम् द्विपदो नश्चतुष्पदः ध्रुवानलपकान् गुर्विति पुरस्तात् प्रत्यञ्चमुपगोहति तस्मात् पुरस्तात् प्रत्यञ्च शूद्रा अवस्यन्ति स्थविमत उपगोहति अप्रतिपादन एवैनां कुरुते धृष्टिर्वा उपवेशः शुचर्लो वज्रो ब्रह्मणा सगंसितः योपवेशेषु सामपृच्छतु यन्विस्मयति अथास्मै नाम गृह्य प्रहरति निरमुन्नुत ओकसः सपत्नो यत्पृतन्यति यद्बाध्येन हविषा इन्द्रयेणं पराशरीर् इहि तिस्रः परावतः इहि पञ्चजनागुम् अदि इहि तिस्रोतिरोचना यावत् सूर्यो असद्दिवि परमान्तापरावतम् इन्द्रो नैतवृत्रः यतो न पुनरायसि शश्वतेभ्यः समाभ्य इति त्रिवृत्ता एष वज्रो ब्रह्मणा सगंसितः शुचैवेनं विद्वा येभ्यो लोकेभ्यो निर्णुद्य वज्रेण ब्रह्मणा स्तृणुते हतो सापवदिष्मामित्याहस्तृत्यै यन्विश्यात्तञ्जायेर् शुचैवैनमर्पयति प्रजापतिरकामैरबहोद्भोजान् स्यामिति स एतन्दशहोदारमपश्यत् तं प्रायुङ्ग तस्य प्रयुक्तिबहोद्भोजानभवत् यः कामयेरबहोद्भोजान् स्यामिति स दशहोदारं प्रयुञ्जीत बहोरेव भोजान् भवति सो कामयेत वीरो महाजायेतेति स दशहोदश्चतुर्होदारं निर्ममीत तं प्रायुङ्ग तस्य प्रयुक्तीन्द्रो जायत यः कामयेत वीरो महाजायेतेति स चतुर्होदारं प्रयुञ्जीत आस्य वीरो जायते सो कामयेत पशुमान् स्यामिति स चतुर्होतुः पञ्चहोदारं निर्ममीत तं प्रायुङ्ग तस्य प्रयुक्तिपशुमानभवत् यः कामयेत पशुमान् स्यामिति स पञ्चहोदारं प्रयुञ्जीत पशुमानेव भवति सो कामयेतर्तवो मे कल्पेरन्निति स पञ्चहोदषड्होदारं निर्ममीत तं प्रायुङ्ग तस्य प्रयुक्तिर्तवोऽस्माकल्पन्त यः कामयेतर्तवो मे कल्पेरन्निति स षड्होदारं प्रयुञ्जीत कल्पन्ते स्मा ऋतवः सो कामयेतोमपस्सोपजाजी स्याम् आमे सोमपस्सोपजाजी जायेतेति स षड्होतुः सप्तहोदारं निर्ममीत तं प्रायुङ्ग तस्य प्रयुक्ति सोमपस्सोमजाच्यभवत् आस्य सोमपस्सोमजाच्य जायत यः कामयेत सोमपस्सोमजाजी स्याम् आमे सोमपस्सोमजाजी जायेतेति स सप्तहोदारं प्रयुञ्जीत सोमप एव सोमजाजी भवति आस्य सोमपस्सोमजाजी जायते ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् नौ